जयचितिबलो रामो लक्ष्मणस्य महाबलः राजा जयतु सुग्रीवो राघवेणाभिपालितः श्रीआञ्जनेयसहस्रनामस्तोत्रं हनुमान् श्रीप्रदो वायुपुत्रो रुद्रो वीर वीरस्य ग्रामवासो जनाश्रयः धनदो वीरो वीरोनिधिपतिर्मुनिः पिङ्गाक्षोः वरदो वाङ्मी सीताशोकविनाशकः शिवः सर्वः परो व्यक्तो व्यक्ताव्यक्तो धराधराः पिङ्गकेशपिङ्गरोमा श्रुतिगम्यः सनातनः अनादिर्भगवान् देवो विश्वहेतुर्जनाश्रयः आरोग्यकर्ता विश्वेशो विश्वनाथो हरीश्वरः भर्गो रामो राम भक्त कल्याण प्रकृति स्थि विश्वभरो विश्वमूर्तिर्श्वाकारस्वपह विश्वात्मा विश्वा विश्वा विश्वास्योध विश्वो विश्वहरो रविः विश्वचेष्टो विश्वगम्यो विश्वध्येयः कलाधरः प्लवङ्गमः कपिश्रेष्ठोः ज्येष्ठोः विद्यावनेचरः बालो वृद्धो युवा तत्त्वं तत्त्वगम्य सुखो ह्यजः अङ्गनासोऽनुरव्यग्रो ग्रामशान्तो धराधरः भूर्भुवःस्वर्महर्लोको जनर्लोकः जनलोक प्रणवो प्रणव मल शिवोधर्म प्रतिष्ठाता रामष्गुन प्रिय गोस्पदीवारासी पूर्ण कामो धरापति रक्षोघ्नः पुण्डरीकाक्ष शरणागतवत्सलः जानकी प्राणदाता च रक्षः प्राणापहारकः पूर्णसत्त्वः पीतवासाः दिवाकरसमप्रभः द्रोणहर्ता शक्तिनेता शक्तिराक्षसमारकः रक्षोघ्नो रामदूतश्च साकिनी जीवहारकः भुभुक्कार हताती गवतभेदन हेतुमांशु बीज विश्वकर्ता विस्वर्ता जगद्गु जगत्र जगन्नाथो जगदीशो जनेशर जगत्ता हरिश्रीसो गर्डस्म भ पार्थ ध्वजो वायुपुत्रो परब्रह्मपुच्छो मितभ ब्रह्मपुछ पर ब्रह्मपुछ सुग्रीवादुवान वानेशर कलस्थाई चिरंजीवी प्रसन्नस्य से सदाशिव सनति कीर्तिदायकः कीर्तिः कीर्तिप्रदश्चैव वः उदधिक्रमणो देवा संसारभयनाशनः वार्धिबन्धनकृद्विश्वतेजा विश्वजेता विश्वप्रतिष्ठितः लङ्कारिः कालपुरुषो लङ्केशगृहभञ्जनः भूतावासो वासुदेवो वसुस्त्रिभुवनेश्वरः श्रीरामदूतः कृष्णस्य लङ्काप्रासादभञ्जनः कृष्णः कृष्णस्तुतः शान्तः शान्तिदौ विश्वपावनः विश्वभोक्ता च मारिघ्नो ब्रह्मचारी जितेन्द्रियः गोलाङ्गुली ीलाङ्गूल हतराक्षसः समीर तन, वीरो वीरमारो जयप्रदः जगन्मङ्गलदः पुण्यः पुण्यश्रवणकीर्तनः पुण्यकीर्तिः पुण्यगतिर्जगत्पावनपावनः देवेशो जितरोधश्च रामभक्तिविधायकः जातो ज्येयो सभस्साक्षी चेतश्चैतन्यविग्रहः ज्ञानदः प्राणदः प्राणो जगत्प्राणसमीरनः विभीषणप्रियसूरः पिपलाश्रयसिद्धिदः सुहृत्स् सुहृत्सिद्धास रया हां कालहा काल भक्षक भर्चिता हां लंकेशन निधनस्थायी लंकादाह का ईश्वर हां चंद्र सूर्याग्नि नेत्रस्या कालाग्नि हे प्रलयांतका हां कपिला हा, कपीसा हा, हा, प्रमेयात्मा रेवत्यादि निवारका लक्ष्मणप्राणदाता च जीवनहेतुकः रामध्येयो हृषीकेशो विष्णुभक्तो जटीबलिदेवारिदर्पः होता जगत्कर्ता जगत्प्रभुः नगरग्रामपालस्य शुद्धो बुद्धो निरन्तरः निरञ्जनो निर्विकल्पो गुणातीतो भयङ्करः हनुमांसदुराराध्य स्तपस्साध्यो मरेस्वर जानकीघनशोकोत्थतापहर्ता परात्पर वाय सदसद्रोणप कारण प्रकृते पर भाग्यदो निर्मलो नेता पुछल का विदा पुछबंधो यात धानो यातरीपु प्रिय छायापहारी भूतेशो सद्गति सगतिद प्लवङ्गमेश्वरः क्रोधः क्रोधसंरक्तलोचनः क्रोधहर्ता तापहर्ता भक्ताभयवरप्रदः भक्तानुकम्पी विश्वेशः पुरुहूतः पुरन्दरः अग्निर्विभावसुर्भास्वान् यमो निरुतिरेव च वरुणो वायुगतिमान् वायुः कौबेर ईश्वरः रविचंद्रह कुजस सोमियों गुरुहु काव्यह सनेश्चरहां राहु केदर मरुधात मरुधोता धाथा हरता मसकीकृतदेवारिः दैचारिर्मधुसूदनः कामः कपिः कामपालः कपिलो विश्वजीवनः भागीरथीपदाम्भोजा सेतुबन्धविशारदः स्वाहा स्वधा हविः कव्यं हव्यकव्यप्रकाशकः स्वप्रकाशो महावीरो लघुश्चामितविक्रमः प्रणीनोऽढिगणति गण गतिमा सद्गति पुरषोत्तम जगदात्मा जगज्यो निर्जगद्त ह्यनतक विपा निष्क महां महदहृतिथिवी हप हापो वहक्ल एवं क्षेत्र क्षेत्रपालीसागर पुराणस्य खेचरो भूचरो मनहो हिण्यगर्भ वि सांपति वेदातीधे वेदारक प्रतिग्रमस्थित सज्जस्फूर्तिदाता गुणाक नक्षत्रूता कलपादप चिंतामिर्गुनिधि प्रजापतिरनुत पुण्यश्लोकारातिर्ज्योतिष्मापति किलिकल्यात्स्थभूत प्रेतपिशाचक ऋणत्रयह सूक्ष्मस्थूल सर्वतुमा अपस्महर स्मृत स्मृता स्मृता श्रुतिर्गाधा स्मृतिरन्मनुः स्वर्गद्वारः प्रजाद्वारो मोक्षद्वारः कपीश्वरः नादरूपः परब्रह्मा परब्रह्म ब्रह्मा, ब्रह्मा, ब्रह्मा पुरातनः एको नैको शुक्लस्वयं ज्योतिरनाकुलः ज्योतिर्ज्योतिरनादिश्च सात्विको राजसत्तमः तमो हर्तो निरालम्बो निराकारो गुणाकरः गुणाश्रयो गुणमयो बृहत् बृहज बृहधनुर्ब बृह पाद बृहन्मूर्ध बृहस्व बृहत्कर्ण बृहन्नासो बृहनेो बृहद बृहज्जत्नो बृहचेष बृह्पुछ बृहत्क बृहद गतिर्बृ बृहत्ो बृहल्लोकफलप्रद बृह्शक्तिर्बृद्वान् छलदो बृहदीश्वरः बृहल्लोकनुतो दृष्टा विद्यादाता देवाचार्य सत्यवादी ब्रह्मवादी कलाधरः सप्तपातालगामी च मलयाचलसंश्रयः उत्तराशास्थितश्रीदो दिव्यौषधवशङ्करः शाखामृगः कपीन्द्रश्च पुराणश्रुतिसञ्चरः चतुरो ब्राह्मणो योगी योगगम्यः परात्परः अनादिनिधनो व्यासो वैकुण्ठः पृथिवीपतिः पराजितो जितारातिः सदानन्दश्च ईशिता गोपालो गोपतिर्गोप्ता कलिः कालः परात्परः मनोवेगी सदा योगी संसारभयनासनः तत्त्वदाताचलत्वज्ञा तत्व प्रकाशक शुद्धो बद्धो निज मुक्त युक्ताकारो जयप्रद प्रलयो मित मायस्या मायाती तो विमत्सर माया निर्जित रक्षस्य माया, माया निर्मित विष्टप मायाश्रयस्य निर्लेपो माया निर्वंचक सुख सुखी सुख प्रदो नागो महेश कृत संस्तव महेश्वर सरभः कलिपावनः रसौ सम्मान सप्तश्चक्षुश्च भैरवी घ्राणो गन्धस्फुर स्पर्शनं च स्पर्शोऽहङ्कारमानदः नेतिनेतिगम्यस्य वैकुण्ठभजनप्रियः गिरीशो गिरिजाकान्तो दुर्वासाः कविरङ्गिराः भृगुर्वसिष्ठः श्यवनस्तुम्बुरर्नारदोमनः विश्वक्षेत्रं विश्वबीजं विश्वनेत्रस्य विश्वपः याजको यजमानस्य पावकः पितरस्तथा श्रद्धा बुद्धिः क्षमातन् तंद्र मंद्रो मंत्रुत स्वर राजूपति कंठमाली संसारसारथि नित्यसपूर्ण कामचकामगुतम गुणप कीसपो भ्राता पिता माता च सहस्रशीर्षा पुषा सहस्राक्ष सहस्रपा कामचि कामदहन काम काम्य फलप्रद मंद मंद्राह च रक्षोघ्न क्षिभार हरौ बलह नखदंष्ट्राईधो विष्णुभक्तौ भयवर प्रदर्प दर्पदो दृप्ता शतमूर्तिरमूर्तिमा महाभोगो महा महा महाद महाकारो महायोगी महातेजा महाज्युति महाकर्मा महानाद महामंत्रो महामति महाशयो महोदारो महादेवात्मको विभु रुद्रकर्मा क्रूरकर्मात्नतागम अंबोधि लघन सिंह नितों धर्म प्रमोदन जिताों जयस्सा विजय वायुवाहन जीवदाता सहस्रांशर्मुकुंदो भूरिदिण सिद्धाधस्द सिद्धसकल सिद्धिक सप्तरण सप्तर्षिगण वित सप्ताब्दी लंघनोवीरस सप्तद्विपोर मंडला सुखद सप्तांगराज्य सुखदस सप्तमात्र निशेविता हां सप्तलोके एक मकुटा सप्तसामोपगीतस्य पा सप्त पातालसंश्रयः मेधावी कीर्तिदस् शोकहारी दौर्भाग्यनाशनः सर्ववश्यकरो भर्गो दोषघ्नः पुत्रपौत्रनः प्रतिवादिमोक्षस्तम्भोर्दुष्टचित्तप्रसादनः पराभिचारशमनो दुःख दुःखघ्नो बन्धमोक्षदः नवद्वारपुराधारो नवद्वारनिकेतनः नरनारायणस्तुत्यो नरनाथो महेश्वरः मेखली कवचिखड्गी भ्राजिष्णुर्विष्णुः सारथिः बहयोजनविस्तीर्णपुच्छः पुच्छः दुष्टग्रहनिहन्ता चापिशाचग्रहः बालग्रह विनाशी चर्मोनीता कृपाक उग्रकृत उग्रवेग उग्रनेशतु शतक्रतु शतमस्तुतस्तुस्तुति समग्र समग्रगणशाली च रक्षो रक्ष विनाशकोघस्थ ब्रह्मेश श्री श्रीधरो भक्तवत्सल मेघनाथों मेघरूपो मेघवृष्टि निवारक मेघजीवनहेतु मेघश्याम परात्मक विद्या बोधत्याशारद अमोघो अमोघो मोघवृद्धिश्चोनिष्टनाशक अर्धोनर्धपी च समर्थो रामसेवकः अर्थीधन्यसुरारादिः पुण्डरीकाक्ष आत्मभूः सङ्कर्षणो विशुद्धात्मा विद्याराशिस्सुरेसुरः अचलोद्धारको नित्यसेतुकृद्रामसारथिः आनन्दः परमानन्दो मत्स्यः कूर्मो निधिस्समः वराहो नारसिंहश्च वामनो जमदग्निजः रामः कृष्णशिवो बुद्धः रामाश्रयो हरः नन्दीभृङ्गे च चण्डी च गणेशो गणसेवितः घनसेवितः सुराध्यक्षो विश्रामो जगताम्पतिः जगन्नाथः कपिश्रेष्ठसर्व वासदाश्रयः सुग्रीवादिस्तुतस्यान्त सर्वकर्म प्लवङ्गमः नखधारितरक्षश्च नखायुधविशारदः कुशलसुधनशेषो वासकिस्तक्षक स्वर् स्वरः स्वर्णवर्णो बलाढ्यश्च रामपूज्यो घनासनः कैवल्यदीपः कैवल्यो गरुडः पन्नगो गुरुः किल्यारावहतारादिगर्वः पर्वतभेदनः वज्राङ्गो वज्रवेगस्य भक्तो वज्रनिवारकः नखायुधो मनिग्रीवो ज्वालामालीचभास्करः प्रौढप्रतापस्तपनो भक्ततापनिवारकः शरणं जीवनं भोक्ता नानाचेष्टो ह्य चंचल सुस्वस्थो दुखशमन पवनात्मज पावन पवन का सहनो बल मेघनाद ऋपुर्मेघनाद संभतराक्षसा क्षरो क्षरो विनीतात्मा वाणरसा श्रीकंठस्थस्सहनायक अस्थूलस्वनुर्भो देवस्मृतिनाशन आध्यात्म विद्या सारस्य आध्यात्म कुशलस्वधि ही अकलमश सच्चे हैं तो हो सच्चे का सच्च गोच सच्चे गोचर हाँ सच्चे गर्भ सच्चे रूपस सच्चा है सच्चा अंजना प्राणा लिंगस्य वायु वंशोद्भावस्वधि ही भद्ररूपो रुद्ररूपस रूपस चित्र चित्ररूप धृत मैनाकवन्दितः सूक्ष्मदर्शनो विजयोजयः क्रान्तदिङ्मण्डलो रुद्रः प्रकटीकृतविक्रमः कम्बकण्ठः प्रसन्नात्मा ह्रस्वनाशो वृकोवरः लम्बोष्टः कुण्डली चित्रमाली योगतत्परः विपश्चित् कविरानन्दविग्रहोऽनन्यशासनः फल्गुनीसूनुरव्यग्रो योगात्मा योगिनां वरः योगवेद्यो योगवक्त्रो योगयोनिर्दिगमदिगमटरः आकारादिक्षकारान्ता वर्णनिर्मितविग्रह उलूखलमुखसिंहसंस्तुतः परमेश्वरः सृष्टजङ्घ जंघ श्लिष्टजानु श्लिष्ट पिखाधर सुशर्मा मितयण पराय जिष्णुर्भवषु रोचिष्णु रोचिष्णुर्घसीष्णुस्थाव हरिहृद्रानदक्षकंपनो भूमिकंपन गुण प्रवाहसूत्रात्वतरागस्तुति नागकन्या भयध्वंसिमर्ण कपाल भृत अनाकुलो भवोपायो नपायो वेदपारगः अक्षरः अश्टांग, पुरुषो लोकनाथो रक्षः प्रभुर्दृढः अष्टाङ्ग अष्टाङ्ग्ययोगफलभुक्सत्यसन्धः पुरस्तुतः श्मशानस्थाननिलयः प्रेतविद्रावणक्षमः पञ्चाक्षरपरः पञ्चमातृको रञ्जनध्वनध्वजः योगिनिबृन्दवन्द्यस्या शत्रुघ्नोऽनन्तविक्रमः ब्रह्मचारीन्द्रियरिपु धृतर्दण्डो दशात्मकः अप्रपञ्चस्सदाचारासूरसेनविदारकः वृद्धप्रमोदश्चानन्दसप्तजिह्वापतिर्धरः नवद्वारपुराधारः प्रत्यग्रसामगायकः षट्चक्रधामा स्वर्लोको भयहृन्मानदोमदः सर्ववस्यकरः शक्तिर्नेता सा चानन्तमङ्गलः अष्टमूर्तिधरो नेता विरूपस्सर्वसु सुन्दरः धूमकेतुर्महाकेतुस्सच्चकेतुर्महारथः नन्दिप्रियः सत्वस्वतन्त्रश्च मेखली समरप्रियः हा, लोहाङ्गः हा, सर्वविद्धन्वीषट्कलस्सर्व ईश्वरः फलभुक्फलहन्तश्च हस्तस्या सर्व कर्म फल प्रदाह धर्माध्यक्षो धर्माभालो धर्मो धर्मप्रदोर धर दहा पञ्चम्यं सत्यत्वज्ञस्तारका ब्रह्मात तपरहा सूली माली, गर्भो निशाचर रक्तांबरधरोक्क्त रक्ता वनमाली सुभांगस्य श्वेत स्वेतांबर युवा जय जयपरिरीवा सहस्रवदन कवि साकनी ढाकिनी भूतौ भूतौघ भजन सजो जाता कामगतिर्जानमूर्तिश्क शंभुतेजा सा विष्णुक्त प्लवंगम चतुर्नवंत्र पौलश्चदर्प सर्वक्ष्मीप्रदसा संगत प्रिय ईडिता स्मृतिर्बीज सुरेसान संसार भयनासन उत्तमश्रीपरीवारी मात वि, मातर चादृक् सदागतिर्मात पादाब्ज पदाब्प नीलप्रियो नीलवर्णो नीलवर्णप्रियसुहृत् रामदूतो लोकबन्धुरन्तरात्मा मनोरमः श्रीरामध्यानकृद्वीरसदा किंपुरुषस्तुतः रामकार्यान्तरङ्गस्य शुद्धिर्गतिरनामयः पुण्यश्लोकः परानन्दः परेशः प्रियसारथिः लोकस्वामी मुक्तिदाता सर्वकारणकारणः महाबलो महावीरः पाराभारगतिर्गुरुः समस्तलोकसाक्षी च समस्तः सुरवन्दितः सीता समेत श्रीरामपादसेवा श्री आञ्जनेयसहस्रनामस्तोत्रं सम्पूर्णम् ॐ शान्तिः शान्तिः शान्तिः